श्रीगुरुभ्यो नमः। सर्वोपेता च तद्दर्शनात् इत्यधिकरणम्। अत्र पूर्वाधिकरणशेषवदेव अस्ति। इदमपि अत्यन्तं स्वल्पो विचारः। एकस्यापि ब्रह्मणः विचित्रशक्तियोगाद् उपपद्यते विचित्रो विकारप्रपञ्चः इत्युक्तम्। एकस्यैव विचित्रशक्तियोगात् विचित्रः प्रपञ्चः ततः उत्पद्यते इत्युक्तम्। तत् पुनः कथम् अवगम्यते विचित्रशक्तियुक्तं परं ब्रह्म इति तत्र प्रमाणं प्रदर्शयति तावदेव। तदुच्यते सर्वोपेता च तद्दर्शनादिति। एवञ्च ब्रह्मणः विचित्रशक्तियुक्तत्वे प्रमाणं नास्ति इति पूर्वपक्षकर्तव्यः। अस्ति इति सिद्धान्तः वक्तव्यः तावदेव। सर्वोपेता च तद्दर्शनात् सर्वशक्तियुक्ता च परा देवता इत्यभ्युपगन्तव्यं। कुतः तद्दर्शनात्? तथा हि दर्शयति श्रुतिः सर्वशक्तियोगं परस्याः देवतायाः सर्वकर्मा सर्वकामः सर्वगन्धः सर्वरसः सर्वमिदम् अभ्यात्तः अवाकी अनादरः। कुत्र अस्ति इदं? शाण्डिल्यविद्यायाम् उपासनविधायकवाक्ये विद्यमानानि विशेषणानि। यद्यपि तत्र इदमपि सत्यकामः सत्यसङ्कल्पः इत्यपि तत्रैव। यद्यपि इदम् उपासनार्थम् उक्तं तथापि विद्यमानमेव उच्यते इति। अविद्यमानं तु न, विद्यमानमेव सम्भवति। तथापि अविद्यमानत्वं विशिष्य वक्तव्यमिति नास्ति खलु। तदेव व्यावहारिकं भवतु। व्यावहारिकत्वे सम्भवति सति प्रातिभासिकत्वं नावश्यकम् इति कृत्वा यस्सर्वज्ञः सर्ववित् एतस्य वा अक्षरस्य प्रशासने गार्गि सूर्याचन्द्रमसौ विधृतौ तिष्ठतः। इदम् उपासनप्रकरणे नास्ति। इदं तु तद्बोधनायैव आगतम् इत्येवं जातीयका इति। विकरणत्वान् नेति चेत् तदुक्तम् इति उक्तम्। इदानीं वस्तुगत्या अस्य अधिकरणस्य पूर्वपक्षः मुख्यः पूर्वपक्षस्तु अयं न। किं सर्वशक्तियोगे प्रमाणं नास्ति इति मुख्यपूर्वपक्षो न। द्वितीयसूत्रेण यद् निरस्यते तदेव मुख्यपूर्वपक्षः सः। किं विकरणत्वात् न इति चेत् किं भवति? कार्यकरणसङ्घाताभावे सर्वशक्तियोगेपि सः जगत्कारणं भवितुं नार्हति। किमपि कर्तुं न प्रभवति कार्यकरणसङ्घाताभावात्। लोकवत् लोके दृष्टम् आदाय पृच्छति तावदेव। स्यादेतत् विकरणां परां देवतां शास्ति शास्त्रं विकरणत्वात् विगतकरणत्वात् इत्यर्थः। विकरणं करणरहितं विगतकरणत्वात् इत्यर्थः। करणशून्यत्वात् विकरणां परां देवतां शास्ति शास्त्रम् अचक्षुष्कमश्रोत्रम् अवागमनाः इत्येवं जातीयकम्। कथं सा सर्वशक्तियुक्ता अपि सती कार्याय प्रभवेत्? भवतु सर्वशक्तियुक्तत्वं, तथापि कथं कार्यं कुर्यात्? देवादयो हि चेतनाः। यतः देवादिवत् इत्युक्तं पूर्वस्मिन् अधिकरणे देवादिवत् इत्युक्तं। किं देवादयः तुल्यदृष्टान्ताः न भवन्ति। यतोहि देवादयो हि चेतनाः सर्वशक्तियुक्ताः अपि सन्तः आध्यात्मिककार्यकरणसम्पन्नाः एव। आध्यात्मिककार्यकरण नाम स्वकीयकार्यकरणसम्पन्ना एव ते सन्ति एव। तस्मै कार्याय प्रभवन्तो विज्ञायन्ते। कथञ्च नेति इति प्रतिषिद्धसर्वविशेषायाः देवतायाः सर्वशक्तियोगः सम्भवेदिति चेत् प्रतिषिद्धसर्वविशेषायाः देवतायाः निर्धर्मकस्य परमात्मनः इत्यर्थः। सन्ति स्थूलशरीरमपि अस्ति एव। स्थूलशरीरमपि अस्ति। अस्मदीयं शरीरं यथा ततो विलक्षणं भवेत् तावदेव। स्थूलशरीरं नास्ति इति न समर्थितं। तदनुसारेण उच्यते। इदं पश्यतु। अन्तर्याम्यधिकरणे कार्यकरणसङ्घातशून्यस्य अन्तर्यामिणः अन्तर्यामित्वं कथम् इति प्रश्नः आसीत्। तस्य उत्तरं कथम् इत्युक्ते ये नियम्याः परमात्मना तेषां कार्यकरणसङ्घातो वर्तते।
भवान् परमेश्वरेण नियम्यश्चेत् भवतः कार्यकरणसङ्घातम् एव आदाय परमेश्वरः परमेश्वरेण भवान् नियम्यते इति वक्तुं शक्यते। शरीरं तत्र इयं युक्तिरुक्ता, परन्तु सा अपि युक्तिः अत्र पर्याप्ता न भवति। यतोहि सृष्टिकारणत्वं कथमिति अत्र चोद्यं। स्थितिकाले नियामकत्वं तु एवं समर्थ्यतां, परकीयकार्यकरणसङ्घातमादाय तस्य नियामकः अयं भवति इति। सृष्टेः पूर्वं सोऽपि नास्ति किल। सृष्टेः पूर्वं कथम् अस्य सृष्टृत्वम् इति प्रश्नः। कुलालादीनाम् अशरीराणां सृष्टृत्वं न दृष्टम्। इदम् ईश्वरानुमाने विपरीततर्कः उच्यते। शरीरादिशून्यत्वादिति सत्प्रतिपक्षः क्रियते, तदेव स एव प्रश्नः, स एव आक्षेपः। कार्यकरणसङ्घातशून्यत्वात् कथं सृष्टृत्वम् इति तदेव। तर्हि नियमनकाले अन्यदीयम् आदाय नियमनं कर्तुं शक्येतापि सृष्टेः पूर्वं किं क्रियते इति तर्कयितव्यम्। जीवानां सूक्ष्मशरीरमात्रेण न पर्याप्तमिति। सूक्ष्मशरीरम् अस्तु, जीवानाम् अस्ति, सूक्ष्मरूपेण अस्ति। सूक्ष्मशरीरमपि स्थूलरूपेण नास्ति, तदपि कारणरूपेण एव अस्ति। अस्तु, तदपि न पर्याप्तं। सूक्ष्मशरीरं स्थूलरूपेण अस्ति चेदपि न पर्याप्तं। स्थूलशरीरस्यैव अपेक्षा वर्तते। स्थूलशरीरसम्बन्धं विना स्थूलशरीरसम्बन्धं विना चेतनस्य कार्यानुकूलप्रवृत्तिः नैव दृष्टा, लोकेन दृष्टा तावता पृच्छति। अत्र महत् किमपि अद्भुतं समाधानमपि नापेक्ष्यते, लोकेन दृष्टा तावदेव। कुत्र कः सूक्ष्मशरीराणि आदाय न शक्यते इति, स्थूलशरीरमादाय एव शक्यते। नाम इदानीं पश्यन्तु, नियमनम् अन्यत्। नियमनं नाम किं भवति? तदीयप्रवृत्तौ तस्य नियोजनं, ज्ञायते खलु? तदीयप्रवृत्तौ तस्य नियोजनं तावदेव नियमनं नाम। इदं लोके अस्माभिः बहुधा दृष्टमस्ति। कश्चित् प्रभुः तस्य भृत्यान् नियमयति इत्युक्ते कदाचित् वचसा आज्ञां दत्त्वा त्वमिदं कुरु त्वमिदम् इत्येवं व्यवस्थां कृत्वा नियमयति। अन्यस्तु कदाचित् किं भवति, तस्य दृष्टिमात्रेण तत्र कश्चित् आगत्य तिष्ठति, एवं तिष्ठति, किमपि न वदति, अयं तिष्ठति इत्येतावन्मात्रेण सान्निध्यमात्रेण नियमयति। लोके बहुविधं दृष्टम्, अपि च नियमानुसारेण कार्यं तेन खलु कर्तव्यं। तर्हि तस्य कार्यकरणसङ्घातमात्रेणापि नियमयितुं सः नियन्तुं शक्यः इति वयं निरूपयामः। तद्वदिदं न सम्भवति। इदं तु किं भवति, परमात्मनः एव चेष्टा अपेक्ष्यते इदानीं सृष्ट्यर्थं। तर्हि चेष्टावत् शरीरम् अपेक्ष्यते, तद्विना कथम् इत्येव। अत्र अविद्यैव शरीरम् इत्यपि भामतीकारैः निरूपणं कृतं। नैयायिकैरपि परमाणुरेव शरीरम् इति कश्चित् पक्षः उक्तः प्राचीनैः, दिनकर्याम् अनूदितः अस्ति। एतत् सर्वं शरीरं भवति वा इति तदुपरि प्रष्टव्यं। शरीरं नाम भोगायतनं। भोगायतनम् इति वक्तुं न शक्यते खलु। भोगो नास्ति, तद् नैयायिकरीत्यापि न वक्तुं शक्यते। परमात्मनः भोगायतनं परमाणुः इति न वक्तुं शक्यते इति चेत् तत्र वक्तव्यम्, अत्र शरीरापेक्षा नाम का इति चेत् भोगायतनत्वेन रूपेण भोगायतनापेक्षा न, किन्तु चेष्टार्थम् उपाध्यपेक्षा तावदेव। सा एवं किञ्चित् उपाधिरपेक्षते तावदेव। कञ्चन उपाधिमपेक्ष्य एव सः प्रवर्तते इत्येव सा अपेक्षा अस्ति चेदपि ईदृशी एव सा अपेक्षा। अतः भोगायतनत्वेन रूपेण शरीरस्य अपेक्षा इति कथमपि नास्त्येव। उपाधित्वेन प्रवर्तनोपाधित्वेन कस्यचित् पदार्थस्य अपेक्षा इत्येव। यदि सा इयमेव अपेक्षा, तर्हि नैयायिकरीत्या सा अपेक्षा परमाणुभिः पूरयितुं शक्यते, अस्माकं रीत्या अविद्यया पूरयितुं शक्यते इत्यभिप्रायेण तत्रैव अन्तर्याम्यधिकरणे भामतीकारैः इदं निरूपितमस्ति। एवञ्च कार्यकरणसङ्घाताभावेपि कथं सृष्टिः इति पृष्टे प्रथमतः किं वक्तव्यं, श्रुत्या उच्यते
तदनुसारेण अस्माभिः तदपि आलोचनीयं तावदेव इत्येव। विलक्षणं सामर्थ्यं कश्चित् एवं कुर्यात्। यतः लोके अपि एकरूपेण इदं सर्वं न दृष्टम् इति। यथा नियमनविषये पश्यतु, नियमनम् अनेकथा वर्तते लोके। ईश्वरो न किञ्चित् सुभाषितमस्ति, ईश्वरो न दण्डमादाय कमपि नियमयति इति। एवं बुद्धिं योजयति इति, बुद्धिमपि न योजयति, बुद्धियोजनाय उपायं दर्शयति। बुद्धिस्तु स्वयं प्राप्तव्या अस्माभिः। शास्त्रम् उपदिष्टं न पठ्यते चेत् बुद्धिर्न भवति तावदेव। किं कर्तव्यं किं न कर्तव्यम् इति न जानाति, किं कर्तव्यं तावदेव। एवमेव बलात् बुद्धिं योजयति वा, तदपि न करोति, किमपि न करोति। स्वस्य विवेकः अपेक्षते, अन्या कापि गतिर्नास्ति। अतः इदानीं तत्र वैचित्र्यमात्रेण इदं सर्वं बाधकस्तर्को न भवति इति उक्त्वा समाधानं दीयते तावदेव। लोकानुसारेण कल्पयितव्यं चेत् पूर्वोक्तरीत्या अविद्यामेव उपाधित्वेन स्वीकृत्य तदा अधिष्ठाय ईश्वरः प्रपञ्चं निर्मिमीते इति कथने न कोऽपि क्लेशः इति। एतत् सर्वं मनसि निधाय इदं योजनीयं। यदत्र वक्तव्यं तत् पुरस्तादेव उक्तम् इति समाधानं नोच्यते। यदत्र वक्तव्यम् इदमेव मया उक्तं खलु, सर्वं पुरस्तादेव उक्तं। श्रुत्यवगाह्यम् एव इदम् अतिगम्भीरं ब्रह्म न तर्कावगाह्यं न च यथा एकस्य सामर्थ्यं दृष्टं तथा अन्यस्यापि सामर्थ्येन भवितव्यम् इति नियमोऽस्ति। तत्र कुलालादेः सशरीरस्यैव घटादिनिर्माणे सामर्थ्यं दृष्टम् इति कृत्वा अन्येनापि तथैव भवितव्यम् इति नास्ति। परमकारणेनापि तथैव भवितव्यम् इत्यपि दृष्टम्। आम्, तत्र यः न्यायः सहकार्यन्तरम् अपेक्ष्य स्वापेक्षया अत्यन्तभिन्नं सहकार्यन्तरम् अपेक्ष्य तद् वक्तव्यम्। अत्रापि भिन्ना भिन्ना तु माया वर्तते एव, अत्यन्तभिन्ना किञ्चित् नास्ति इत्येव परमात्मविषयेपि। अतः एतत् सर्वं वैचित्र्यं तावदेव, एकरूपेण नियमस्तु नास्ति अस्मिन् विषये लोके। देवादिवदपि लोके इत्यत्र देवादयस्तु कथं कुर्वन्ति? कुलालादिषु दृष्टो नियमः देवादिषु व्यभिचरितः, तर्हि तथा नियमः लोके एव नास्ति इति ज्ञायते। इति स्थिते परमकारणस्य परमात्मनः विषये एते तर्काः बाधकाः न भवन्ति। यद्यपि लोकदृष्टिम् ईषत् परित्यज्यैव अत्र निर्णयः कर्तव्यः, तथापि सः कर्तुं शक्यते। लोके एव एकविधत्वाभावः, तन्तुनाभः तन्तुं सज्जते, तत्र सर्वत्र व्यभिचरितं। तस्मात् लोके एव यदा एकरूपो नियमो न भवता कर्तुं शक्यते, तर्हि अत्र कथं प्रश्नः क्रियते इत्येव। न च यथा एकस्य सामर्थ्यं दृष्टं तथा अन्यस्यापि सामर्थ्येन भवितव्यम् इति नियमोऽस्ति इति प्रतिषिद्धसर्वविशेषस्यापि ब्रह्मणः सर्वशक्तियोगः सम्भवति अविद्याकल्पितरूपभेदोपन्यासेन उक्तमेव। अविद्याकल्पितरूपभेदः अस्य वर्तते परमेश्वरस्य। यद्यपि सः अविचित्रः स्वरूपेण एकरूपः चिन्मात्रः, तथापि अविद्याकल्पितरूपभेदः अस्ति एव। कल्पिता इति किमर्थं योजितम्? अविद्या निर्मिता इत्येव उच्यताम्। इत्युक्ते प्रतिषिद्धत्वात्, प्रतिषिद्धसर्वशक्तिः सः अविद्याकल्पितरूपवांश्च इत्युक्ते अविद्याकल्पितं तद् रूपं वास्तविकं न इत्येव ज्ञातव्यं खलु, अन्यथा प्रतिषेधस्तु व्यर्थः स्यात्। अतः प्रतिषेधश्रुतिम् आदाय एव योगः समर्थनीयः, न तु वास्तविकविचित्रशक्तियोगः, किन्तु अविद्याकल्पितविचित्रशक्तियोगः वर्तते। तथा च शास्त्रम् अपाणिपादो जवनो गृहीता पश्यत्यचक्षुः सशृणोत्यकर्णः इत्याकरणस्यापि ब्रह्मणः सर्वसामर्थ्ययोगं दर्शयति। श्रुतिरपि विपरीतं वदति, विपरीतं वदन्ती श्रुतिः इदमेव ग्राहयति, एकं वास्तविकम् अन्यद् औपाधिकमिति। ईशावास्ये उक्तम्, एकं वास्तविकम् अन्यद् औपाधिकमिति। तत्रापि ईशावास्ये विपरीतकल्पना वर्तते, विपरीतम् उच्यते। तत् सर्वत्र एवमेव, एकं वास्तविकम् अन्यद् अवास्तविकम्। अपाणिपादो जवनो गृहीता, अपाणिपादः सन्नपि जवनः गृहीता च, पाणिर्नास्ति परन्तु वेगेन धावति। जवनो नाम तथैव अर्थः, पादो नास्ति वेगेन धावति, पाण्यभावेपि गृह्णाति
इत्युक्ते अनेन किं लभ्यते कार्यकरणसङ्घाताभावेपि कार्यकरणसङ्घातेन यन्निर्वर्तनीयं तत् शक्तिविशेषमात्रेण निर्वोढुं शक्यते इति कार्यकरणस्थानापन्ना इयं शक्तिः इयं शक्तिश्च केवलं शक्तिः न किन्तु कार्यकरणस्थानापन्नापि सा भवति इति लभ्यते इति अभिप्रायः ब्रह्मणः सर्वसामर्थ्ययोगं दर्शयति इदं च सर्वसामर्थ्यम् आविद्यकम् इति च न विस्मर्तव्यम् इति अधिकरणं समाप्तं तावदेव अग्रे निर्मितं नाम वास्तविकम् इति अभिप्रायः न वक्तव्यः इति इत्येव सत्यं मया तेनाभिप्रायेण उक्तं लोके निर्मितमिति कथनेपि तुल्यमेव विशेषः कोऽपि नास्ति एवं तथैव न प्रयोजनवत्वात् लोकवत्तु लीलाकैवल्यम् इति सूत्रद्वयम् अत्र आद्यं पूर्वपक्षसूत्रं द्वितीयं तु सिद्धान्तसूत्रम् अन्यथा पुनश्चेतनकर्तृत्वं जगतः आक्षिपति चेतनकर्तृकत्वं जगतः पुनः प्रकारान्तरेण आक्षिपति न खलु चेतनः परमात्मा इदं जगद्बिम्बं विरचयितुमर्हति कुतः प्रयोजनवत्वात् प्रवृत्तीनां चेतनो हि लोके बुद्धिपूर्वकारी पुरुषः प्रवर्तमानो न मन्दोपक्रमाम् अपि तावत् प्रवृत्तिम् आत्मप्रयोजन अनुपयोगिनीम् आरभमाणो दृष्टः किमुत गुरुतरसंरम्भाम् अयमेव तर्कः प्रयोजनमनुद्दिश्य न मन्दोपि प्रवर्तते अयं तु परमात्मा अवाप्त समस्तकामः नित्यतृप्तः इति श्रुतौ श्रूयते तर्हि स्वप्रयोजनं नास्ति स्वप्रयोजनाभावे कथं सृजेत् तावदेव चेतनो हि लोके बुद्धिपूर्वकारी पुरुषः प्रवर्तमानो न मन्दोपक्रमामपि तावत् प्रवृत्तिं मन्दोपक्रमा इत्युक्ते स्वल्पायासामपि प्रवृत्तिं स्वप्रयोजनाभावे आत्मप्रयोजन अनुपयोगिनीम् आरभमाणो नैव दृष्टः किमुत गुरुतरसंरम्भां जगन्निर्माणानुकूला प्रवृत्तिः सामान्या नास्ति कथम् आरभते इति भवति च लोकप्रसिद्ध्यनुवादिनी श्रुतिः न वा अरे सर्वस्य कामाय सर्वं प्रियं भवत्यात्मनस्तु कामाय सर्वं प्रियं भवति लोकप्रसिद्ध्यनुवादिनी श्रुतिः लोके एवमेव प्रसिद्धिः स्वस्य प्रयोजनं विना किमपि न करोति इति अयं कोऽपि दोषो न तथैव भवितव्यं तत्र स्वभावः इत्युक्ते पुनः दोषः इति न वक्तव्यं गुरुतरसंरम्भा च इयं प्रवृत्तिर्यदुच्चावच प्रपञ्चं जगद्बिम्बं विरचयितव्यं गुरुतरसंरम्भा च इयं प्रवृत्तिः यदुच्चावचं प्रपञ्चं जगद्बिम्बं विरचयितव्यं यदि इयमपि प्रवृत्तिश्चेतनस्य परमात्मनः आत्मप्रयोजनोपयोगिनी परिकल्प्येत परमेश्वरस्यापि अनेन किञ्चित् प्रयोजनमस्ति इति कल्प्यताम् एतद्दोषपरिहाराय इति तदेव यदि परिकल्प्येत परितृप्तत्वं परमात्मनः श्रूयमाणं बाध्येत प्रयोजनाभावे वा प्रवृत्तिभावोऽपि स्यात् प्रयोजनं नास्ति इत्युच्यते चेत् प्रवृत्तिर्न स्यात् इति उभयतः पाशारज्जुः एवम् अतः प्रेक्षावतां प्रवृत्तिर्न सङ्गच्छते इत्येव यतोहि उन्मत्तप्रवृत्तिस्तु भवति उन्मत्तप्रवृत्तिः प्रयोजनम् अनुद्दिश्यापि यत्किञ्चित् करोति सः इति दृश्यते प्रेक्षावत् प्रवृत्तिर्न सङ्गच्छते इत्येव किं भो उन्मत्तप्रवृत्तिस्थलेपि उन्मत्तः किञ्चित् अविद्यमानं फलम् उद्दिश्य एव उन्मत्तोपि प्रयोजनवत्त्वभ्रान्त्या करोति इति सम्यक् तदेव सत्यम् अङ्गीकरोमि उन्मत्तोपि प्रयोजनवत्त्वभ्रान्त्या करोति इति सम्यगेव खलु प्रयोजनवत्त्वं वस्तुगत्या न स्यात् परन्तु प्रयोजनं भवति इति किमपि आलोच्य करोति किमपि तथा चेष्टाविशेषं करोति सः किमर्थम् एवं चेष्टते इति पृष्टे एवं किमर्थं करोति इति पृष्टे तस्य कश्चन आनन्दः तावदेव तद् अनुसन्धाय करोति वा न ज्ञायते आलोचनीयम् अस्तु तथा स्वीकार्येपि
किम् उन्मत्ततुल्यता न वक्तव्या, प्रेक्षावत्वभङ्गः स्यात्। प्रेक्षावत्वं वक्तव्यम्। अवश्यं तु प्रेक्षावतां प्रवृत्तिर्तथा न दृश्यते इति। अथ चेतनोऽपि सन् उन्मत्तः, अग्रे तदेव उच्यते, चेतनोऽपि सन् उन्मत्तः बुद्ध्यपराधात् अन्तरेणैव आत्मप्रयोजनं प्रवर्तमानो दृष्टः। बुद्ध्यपराधात्, बुद्धेः दोषो वर्तते, बुद्धौ निश्चयसामर्थ्यं नास्ति इति कृत्वा यत्किञ्चित् प्रवर्तमानो दृष्टस्तथा परमात्मा अपि प्रवर्तिष्यते इत्युच्येत। तथा सति सर्वज्ञत्वं परमात्मनः श्रूयमाणं बाध्येत। एवं किल, यथा उन्मत्तस्य तु बुद्ध्यपराधादेव खलु सः उन्मत्तो जातः, तर्हि परमात्मनोपि बुद्ध्यपराधः कश्चित् वर्तते इति कल्पनीयं स्यात्। तर्हि सर्वज्ञत्वं तेन सह योजयितुं न शक्यते, अतः सर्वज्ञत्वं श्रूयमाणं बाध्येत। तस्मात् अश्लिष्टा चेतनात् सृष्टिः इति। अश्लिष्टा नाम अनुपपन्ना, चेतनात् सृष्टिः, एतादृशात् परमेश्वरात् सृष्टिः उच्यमाना अनुपपन्ना एव इति। अयं प्रश्नस्तु साङ्ख्येनैव कर्तव्यः, न नैयायिकादिना। यतः नैयायिकादिना अपि अस्य उत्तरं वक्तव्यम्, अस्य प्रश्नस्य तु उत्तरं नैयायिकादिना अपि वक्तव्यं, साङ्ख्येन न वक्तव्यं। यतः तस्य मते ईश्वरो नास्ति इति कृत्वा, अतः साङ्ख्येनैव अयं प्रश्नः कर्तव्यः, न तु नैयायिकादिना। लोकवत्तु लीलाकैवल्यं समाधानम्। इदानीं समाधानं यदा उच्यते अंशद्वयस्य समाधानं वक्तव्यम्। एकं तु इयं गुरुतरसंरम्भा प्रवृत्तिः इत्युक्तं, सा भञ्जनीया। अस्मद्दृष्ट्या गुरुतरसंरम्भा भवेत्, परमात्मदृष्ट्या तु इयं गुरुतरसंरम्भा कापि प्रवृत्तिर्नास्ति इति एकं वक्तव्यम्। अपि च इयं व्याप्तिः प्रयोजन अनुसन्धानं विना कोऽपि न प्रवर्तते। अत्र विकल्पयितव्यं, प्रयोजनं विना न प्रवर्तते इत्यभिप्रायो वा, प्रयोजन अनुसन्धानं विना न प्रवर्तते इत्यभिप्रायो वा। तत्रापि प्रयोजनं विना इत्यस्य स्वप्रयोजनं विना इति अभिप्रायो वा इत्यादि विकल्पयितव्यं। तत्र स्वप्रयोजनं विना न प्रवर्तते इति लोके दृष्टं खलु। स्वप्रयोजनं विना न प्रवर्तते इत्येव लोके दृष्टं। स्वप्रयोजनं विना न प्रवर्तते, स्वप्रयोजन अनुसन्धानं च विना न प्रवर्तते इति लोके दृष्टम् इति वक्तव्यं। तत्र स्वप्रयोजनं विना इति अंशं पश्यामः। स्वप्रयोजनं विना लोके न प्रवर्तते इति सत्यं, तथैव दृष्टं, परन्तु स तर्कः परमात्मनि न प्रवेशयितुं शक्यते। यतोहि स्वप्रयोजनं विना लोके न प्रवर्तते कोऽपि इति कुतः दृश्यते इति चेत् स तु स्वस्य किञ्चित् प्राप्तुमेव प्रवर्तते। अवाप्तसमस्तकामो नास्ति लोकः, किन्तु प्राप्तव्यकामः। तर्हि अनेन इदं भविष्यति इति निश्चित्य प्रवर्तते इति कृत्वा स्वप्रयोजनं विना न प्रवर्तते इति वक्तुं शक्यते। परन्तु परमात्मनस्तु अवाप्तसमस्तकामत्वादेव स्वप्रयोजनम् इति अंशः नापेक्षते। परप्रयोजनं तु अस्ति एव। प्रयोजनं विना परमात्मा न प्रवर्तते इति नास्ति। यथा प्रयोजनं तस्य नास्ति चेदपि प्राणिनां तु वर्तते। सृज्यमान प्रपञ्चेन भोक्तारः प्राणिनः उपकृताः भवन्ति इति कृत्वा तेषां प्रयोजनं तु अस्ति एव, तेषां प्रयोजनमस्ति। लोकेपि स्वप्रयोजनं कश्चित् पृच्छेत्, स्वप्रयोजनं विनापि लोके बहवः प्रवर्तन्ते महात्मानः लोकसङ्ग्रहार्थम् इति। पश्यन्तु के प्रवर्तन्ते तथा, जीवन्मुक्ता एव। यदि कश्चित् जीवन्मुक्तः स्यात्, जीवन्मुक्तेः प्राक् तादृशी प्रवृत्तिः नैव उपपादयितुं शक्यते इत्येव अन्यत्र भाष्यकारैः उक्तं। सूक्ष्मेक्षिकया परीक्ष्यमाणे नूनं किञ्चित् स्वप्रयोजनम् अन्ततः भविष्यत्येव, अन्ततः सूक्ष्मं किञ्चित् स्वप्रयोजनं भवत्येव। अत्यन्तं दुःखी कश्चिदस्ति, तं दृष्ट्वा तस्य साहाय्यार्थं मया किमपि क्रियते इति मन्यताम्। अत्रापि अन्ततो गत्वा दृष्टम् अदृष्टं च प्रयोजनमस्ति, तत्र अदृष्टादिप्रयोजनं नानुसन्धीयते नास्तिकः नास्तिकेन इति मन्यताम्। नास्तिकोऽपि तथा सज्जनः कश्चित् नास्तिकः, तस्मै तदेव आध्यासिकं दुःखं जायते। नास्तिकोऽपि कश्चित् यदि सज्जनो वर्तते,
लोके सज्जनः भवेत् खलु कदाचित् ईश्वरो नास्ति इति सः मन्यते परन्तु नाङ्गीकरोति ईश्वरं नाङ्गीकरोति भवतु सज्जनः प्रवर्तते सोऽपि किमर्थं तर्हि प्रवर्तते इति प्रष्टव्यम् अवश्यं तेन वक्तव्यम् अयं मम सहजीवी तस्य दुःखं मया दृश्यते ममापि खेदो जायते इति अन्ततो गत्वा स्वखेदनिवृत्तिः तस्य प्रयोजनमस्ति एव इदम् अनुसन्धाय प्रवर्तते वा इत्युक्ते अनुसन्धायैव पृष्ठे सति सः कदाचित् न अङ्गीकुर्यात् तत् चित्तशोधनं कर्तुं चित्तवृत्तीनां परीक्षां कर्तुं सामर्थ्याभावात् व्युत्पत्त्यभावात् वयं तु व्युत्पन्नाः चित्तवृत्तयः कथं प्रवर्तन्ते कुत्र कस्य अध्यासो जातः इति परीक्ष्य यदा परीक्षां कुर्मः अवश्यं मम दुःखनिवृत्त्यर्थमेव मया तद् दत्तम् इत्येव भविष्यति इत्येव भवति महान् क्लेशो जातः मम तद् दृष्ट्वा एवं वर्तते खलु किमपि कुर्मः एवञ्च स्वप्रयोजनं तत्रापि सर्वत्र परीक्ष्यमाणे किञ्चित् स्वप्रयोजनं पुरस्कृत्यैव सर्वोपि प्रवर्तते इत्येव तथा च लोके कुतः तथा दृश्यते इत्युक्ते अवाप्तसमस्तकामो न भवति सः जीवन्मुक्ते कुतः दृश्यते इत्युक्ते जीवन्मुक्तस्तु अवाप्तसमस्तकामः परमात्मवदेव अस्ति इति कृत्वा तत्र प्रयोजन अनुसन्धानं विनापि प्रवृत्तिर्दृश्यते इति उपपादयितुं शक्यते स्वप्रयोजनानुसन्धानं विनापि तर्हि लोकसङ्ग्रहाय या प्रवृत्तिः सा किमर्थं परस्य प्रयोजनम् अनुसन्धाय कुर्यात् अथवा लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि इति रीत्या स्यात् स एव अर्थः इति एवञ्च अनेन किं जातं लोके द्वेधा दृश्यते इत्येव एवञ्च स्वप्रयोजनमनुसन्धाय इति अंशस्तु नावश्यकः स्वप्रयोजनं विनापि भवति अनुसन्धानविषये इतोपि चिन्तनीयम् अनुसन्धानं सर्वत्र जायते वा प्रयोजन अनुसन्धानं विना कापि प्रवृत्तिर्न भवति इति अस्ति वा इति परीक्षणीयं पश्यामः इदानीं सूत्रं पठित्वा लोकवत्तु लीलाकैवल्यं तत्र प्रयोजनमन्यत् प्रयोजन अनुसन्धानमन्यत् सत्यं तावदे न प्रयोजनं विना इत्यस्य स्वप्रयोजनं विना इत्यर्थः इष्टसाधनत्वं लिङ्गर्थः इत्युच्यते खलु इष्टसाधनताज्ञानं प्रवर्तकम् इत्युच्यते खलु तस्य किं स्वेष्टसाधनताज्ञानम् इत्यर्थः यस्य कस्यचित् इष्टसाधनम् इति कृत्वा अहं करोमि वा स्वेष्टसाधनताज्ञानम् इत्यर्थः इष्टसाधनताज्ञानं प्रवर्तकम् इत्यस्य स्वेष्टसाधनताज्ञानं प्रवर्तकम् इत्यर्थः तर्हि प्रवर्तकज्ञानविषयो विधिः इत्युच्यते खलु विधेः लिङ्गर्थः कः इष्टसाधनत्वं न किन्तु स्वेष्टसाधनत्वम् इति न वक्तव्यं कुतः स्वम् इति अंशः अन्यलभ्यः अतः स्वेष्टसाधनत्वं लिङ्गर्थः इति नैयायिकाः न वदन्ति खलु तत्र किं कारणम् इत्युक्ते स्वशब्दार्थः अन्यलभ्यः इति कृत्वा इष्टसाधनत्वं लिङ्गर्थः इत्येव तस्य श्रेष्ठसाधनत्वं लिङ्गर्थः इति नोच्यते परन्तु प्रवर्तकज्ञानं तु स्वेष्टसाधनताज्ञानमेव तथा न इति न वक्तुं शक्यते अस्तु पश्यामः इदानीं भाष्यं तुशब्देन आक्षेपं परिहरति तदुच्यते भाष्यकारेण नोक्तं परन्तु व्याख्याकारैः तत्सर्वं सङ्गृहीतम् एवं तदेव न पृच्छते यथा लोके कस्यचित् आप्तैषणस्य राज्ञः राजामात्यस्य वा व्यतिरिक्तं किञ्चित् प्रयोजनम् अनभिसन्धाय केवलं लीलारूपाः प्रवृत्तयः विहारेषु भवन्ति क्रीडाविहारेषु क्रीडाकाले विहारकाले राजा क्रीडति अमात्यः क्रीडति सः कीदृशः राजा ग्राह्यः इत्युक्ते अवाप्तसमस्तकामः राजा तत् स्थलं स्वीकृत्य दृष्टान्तो वक्तव्यः लोके कस्यचित् आप्तैषणस्य राज्ञः एवं कोऽपि भवति वा इत्युक्ते सर्वथा आप्तैषणः अवाप्तसमस्तकामः कोऽपि अस्ति वा लोके राजा वा भवतु यः कोऽपि नास्ति किल तदेव तस्मिन् अंशे अवाप्तसमस्तकामः
तावदेव विवक्षितम् इत्युक्ते तत्र मनोरञ्जनार्थम् समस्तसामग्रीवान् भवतु इति कृत्वा राजा गृहीतः तस्य मनोरञ्जनार्थं बहु वर्तते सामग्री तथापि तूष्णीं क्रीडति किमर्थम् अनेन अत्र आगत्य क्रीडितव्यं नास्ति एवमेव क्रीडितं तावदेव इति उच्यते खलु एतादृशस्थले व्यतिरिक्तं किञ्चित् प्रयोजनम् अनभिसन्धाय इति वा यथा लोके कस्यचित् आप्तैषणस्य राज्ञः राजामात्यस्य वा व्यतिरिक्तं किञ्चित् प्रयोजनं लीलातिरिक्तं किञ्चित् प्रयोजनम् अनभिसन्धाय इति अपेक्षते अत्र मुद्रणदोषो जातः मम पुस्तके अनभिसन्धाय केवलं लीलारूपाः प्रवृत्तयः क्रीडाविहारेषु भवन्ति क्रीडाविहारेषु भवन्ति अत्र अस्मिन् उदाहरणे ईषत् अस्वारस्यं भवति अस्माकं यतः तत्रापि अन्ततो गत्वा जामितापरिहारः इति भवति खलु यतः अस्माकं विषयेष्वपि बहुषु सत्स्वपि एकस्यां क्रीडायां बहुकालम् आश्रयमाणायां तत्र अस्वारस्यं भवति अन्यत् क्रीडान्तरम् आश्रीयते इति भवति किमपि कार्यं नास्ति चेदपि जामितापरिहाराय एकमेव कर्तुं न शक्यते भिन्नं भिन्नं क्रियते अतः अस्मिन्नपि उदाहरणे ईषत् अस्वारस्यं भवत्येव इति कृत्वा द्वितीयम् उदाहरणम् उच्यते यथा उच्छ्वास प्रश्वासादयः अनभिसन्धाय बाह्यं किञ्चित् प्रयोजनं स्वभावादेव सम्भवन्ति इति अत्र किमपि प्रष्टुं न शक्यते उच्छ्वासनिश्वासयोः या प्रवृत्तिः अस्माकं वर्तते इयं प्रवृत्तिः प्रयोजनमनुसन्धाय न प्रयोजनं नास्ति इति न प्रयोजनमस्ति जीवनमेव प्रयोजनं परन्तु तद् अनुसन्धाय क्रियते वा मया जीवनं कर्तव्यं तस्मात् श्वासोच्छ्वासं करिष्यामि इति न यद्येवं स्यात् तर्हि सुषुप्तौ श्वासोच्छ्वासो न स्यात् अतः श्वासोच्छ्वासादिषु या प्रवृत्तिः सा प्रवृत्तिरेव एवञ्च या प्रवृत्तिः सा प्रयोजनानुसन्धानपूर्विका इति तु व्याप्तिः व्यभिचरिता इति अत्र सूक्ष्ममपि किञ्चित् प्रयोजनम् अनुसन्धाय न क्रियते किन्तु श्वासोच्छ्वासः क्रियते इत्येव अत एव जीवनयोनि यत्नजन्या इयं प्रवृत्तिः इति नैयायिकैः उच्यते इष्टसाधनता ज्ञानजन्य इच्छाजन्यप्रवृत्तिर्न इयं यथा च उच्छ्वासप्रश्वासादयः अनभिसन्धाय बाह्यं किञ्चित् प्रयोजनं स्वभावादेव सम्भवन्ति आदिशब्देन हासरोदनादयः सुख उद्रेके सति मुखे हासः आयाति दुःखोद्रेके सति रोदनम् आयाति अत्र भवदुक्तरीत्या केन कारणेन हसितम् इत्येव प्रश्नः किमर्थं हसितम् इति न किमर्थम् इति पृच्छति किमर्थम् इत्यस्यापि केन कारणेन इत्येव अभिप्रायः तव सन्तोषस्य कारणं किं मम एतत् लब्धम् एवं वा अस्तु तथापि किमर्थं हासः क्रियते इति न पृच्छ्यते इत्येव सः न हासः तस्य हासपदार्थत्वं नास्ति सः हासनाटकं तावदेव तद् नटाः कुर्वन्ति खलु सः न हासः वस्तुतो हासत्वं नास्ति सः हासाभासः इत्येव तथा करणेन एवमेवं सः न हासः रोदनमपि तथैव रोदनस्य किं प्रयोजनम् इत्युक्ते किमपि प्रयोजनं नास्ति अत्रापि लौकिकाः वदन्ति अत्यन्तं दुःखं यदा अस्माकं जातं तदा रोदनं क्रियतां रोदनकरणेन शनैः दुःखं शाम्यति इति लौकिकाः वदन्ति खलु एतदपि अपरीक्ष्यैव वदन्ति एतत् रोदनस्य फलम् इति न तत्र किं भवति दुःखस्य येन केनापि रूपेण प्रकटीकरणे शनैः तत्र आयासविशेषोपि जायते शनैः अन्ततो गत्वा प्रकटीकरणेनापि तत् नश्यति इति न चिरकालं तथा रोदनादिषु क्रियमाणेषु कश्चन तत्त्वनिश्चयो भवति लोके इत्येव
नान्यथा दुःखं निवर्तते तूष्णीम् उच्यते जनैः रोदनेन दुःखं निवर्तते इति रोदनेन किमपि केनापि बहुवारं तद् उक्त्वा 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 वा बहुवारं एवं भवति एवमेव अस्माकम् अनुभवः तद् रोदनेन गच्छति इति किमपि नास्ति रोदनम् इत्यादिकं तत्र सर्वत्र भावहावादयः अनेके जायन्ते क्रमेण अस्माकं किं भवति तस्मिन् तात्कालिको वा कश्चन अपेक्षितः तत्त्वनिश्चयो जायते लोकवैचित्र्यम् अस्माकम् अधीनं नास्ति एवमेव अन्यथा नैव निवर्तते पश्यन्तु नैव निवर्तते सङ्गीतं श्रुत्वा दुःखं निवर्तते इति केचन वदन्ति लोके मनोरञ्जनार्थम् अनेके उपायाः भवन्ति खलु सङ्गीतं तत् आर्षं वा भवतु अनार्षं वा भवतु सङ्गीतम् आर्षं सङ्गीतमपि तथैव अहं सङ्गीतज्ञो भूत्वा एव वदामि न दुःखं निवर्तते अत्यन्तदुःखे उत्पन्ने किञ्चित् सङ्गीतं श्रुत्वा निवर्तते वा न निवर्तते किमपि न भवति जामितापरिहारार्थमेव मनोरञ्जनार्थं ये उपायाः ते सर्वेपि जामितादुःखस्यैव निवर्तकाः भवन्ति दुःखं निवर्तते परन्तु कीदृशं दुःखं जामितादुःखम् इति लोके किञ्चिदस्ति तूष्णीमुपविष्टस्यापि तद्दुःखं भवति अद्य तथा मम उन्मेषो नास्ति इत्युच्यते किं जातं किमपि न जातं कश्चित् क्लेशः अस्ति वा कोऽपि क्लेशो नास्ति तर्हि किमर्थम् एवमेव म्लानवदनो दृश्यते तस्मिन् सन्दर्भे अस्माभिः किं वक्तुं शक्यते म्लानवदनत्वं कथमित्येव कुतः इत्येव मया न ज्ञायते इदमेव जामिता दुःखम् इति वयं वदामः अथवा महति कार्ये निर्वर्तिते सति इतः परं दिनद्वयं मया विश्रमः स्वीकर्तव्यः इति परीक्षानन्तरं भवति खलु तस्मिन् समये किञ्चित् मनोरञ्जनाय किञ्चित् दृश्यते इत्यादिकं भवति इदं दुःखनिवृत्त्यर्थमेव निवर्तनीयं दुःखं कीदृशम् इत्युच्यताम् जामितादुःखम् इत्येव जामितादुःखनिवर्तनाय एव ते सर्वे उपायाः परिकल्पिताः लोके मनोरञ्जनार्थं यत्किञ्चित् आविष्कृतं सर्वं जामितादुःखनिवर्तनाय एव न अन्यस्य कस्यापि दुःखस्य निवर्तनाय अन्यत् यत्किञ्चित् दुःखं तत् तत्त्वनिश्चयेनैव निवर्तते अयञ्च तत्त्वनिश्चयः अन्तः सर्वस्यापि स्वल्पः अस्ति पठितशास्त्राणां सर्वेषामपि वर्तते एव तदादाय ते निवर्तयन्ति तावदेव तत् स्वयमेव अङ्कुरति किञ्चित् कालम् एतादृशव्यवहारे इत्येव संविभागेन ईषत् शाम्यति इति उच्यते कालिदासेन महदपि दुःखं स्निग्धैः संविभागे क्रियमाणे शान्तं भवति इति एतदर्थकं वाक्यं शाकुन्तले वर्तते स्निग्धैः सह संविभागे संवादेन स्निग्धैः सह संविभागे क्रियमाणे महदपि दुःखं शाम्यति इत्येव तत्त्वनिश्चये कथम् उपकरोति इत्युक्ते बहुवारम् इदं यदा उच्यते तदा अयं संसारस्वभावः एतत् सर्वं भवति अस्मदधीनं न अस्मदनधीनं बहु वर्तते इति उक्त्वा स्वयमेव अन्तः आयाति इत्येव परीक्षितम् एवञ्च अस्तु अग्रे गच्छामः एवञ्च अत्र न किञ्चित् फलं प्रयोजन अनुसन्धानं नास्ति प्रयोजनमपि नास्ति अत्र श्वासोच्छ्वास हास दुःख रोदनादिदृष्टान्तेषु को विशेषः इत्युक्ते प्रयोजन अनुसन्धानं नास्ति इत्येव न प्रयोजनमपि नास्ति श्वासोच्छ्वासस्थले प्रयोजनमस्ति हासादिस्थले प्रयोजनमपि नास्ति श्वासोच्छ्वासस्थले प्रयोजनमस्ति हासरोदनस्थले इतोपि विशेषः प्रयोजनमेव नास्ति तस्य साक्षात् किमपि प्रयोजनं नास्ति परन्तु किमर्थं तत् क्रियते इत्युक्ते एवं भवति भाषणकाले अस्माकं हस्तचेष्टादिकं भवति खलु अस्य एव किं प्रयोजनम् इत्युक्ते एवमेव तावदेव स्वभावः न हासस्य न सुखं प्रयोजनं सुखात् जायते तत् सुखात् जायते हासस्य पुनः अन्यत् प्रयोजनं नास्ति किं हासस्य वा भो रोगशमनाय कश्चित् हसति इत्युक्ते सः हासो न इत्युक्तं खलु मया सः हासाभासः तद् अनुसन्धायनातिः अनुसन्धानं कृत्वा हसति चेत् सः हासाभासः अनुसन्धानं कृत्वा रोदिति चेत् सः रोदनाभासः मया बहुत्र दृष्टमस्ति मरणगृहेषु द्वयमपि मया दृष्टमस्ति
द्वयमपि दृष्टमस्ति बुद्धिपूर्वकं केचन रुदन्ति इत्युक्ते यदि मया रोदनं न क्रियेत तर्हि मृतस्य पुरुषस्य विषये मम आदरो नास्ति इत्यन्ये चिन्तयेयुः इत्युक्ते रोदनं कुर्वन्तः दृश्यन्ते तद् दृष्ट्वा अस्माकं हासो भवति कुतः इत्युक्ते तत् कृत्रिममिति ज्ञायते झटिति एवं रोदनम् आरब्धुं बाला एव शक्नुवन्ति अकस्मात् उच्चैः सशब्दं रोदनम् आरब्धुं बाला एव शक्नुवन्ति न वयं यदि क्रियं कुर्वन्ति तर्हि सः रोदनाभासः इति अवगन्तव्यं तस्य प्रयोजनमस्ति तत् प्रयोजनम् अनुसन्धाय क्रियते अतः मया किमुक्तं प्रयोजनम् अनुसन्धाय क्रियमाणस्य हासत्वं वा रोदनत्वं वा नास्ति हासाभासः रोदनाभासः इति वक्तव्यम् अतः वास्तविको यो हासः यद्वा रोदनं तत् प्रयोजन अनुसन्धानं विनैव प्रयोजनं च नास्ति प्रयोजन अनुसन्धानं च नास्ति इति विशेषः सः दृष्टान्तः स्वीकर्तव्यः परमात्मविषये स्वप्रयोजनमपि नास्ति स्वप्रयोजन अनुसन्धानं च नास्ति भ्रान्त्यापि नास्ति इति सः अत्यन्तं समीचीनो दृष्टान्तः इति एवं ईश्वरस्यापि अनपेक्ष्य किञ्चित् प्रयोजनान्तरं स्वभावादेव केवलं लीलारूपा प्रवृत्तिर्भविष्यति इति लीला कैवल्यम् इति सूत्रस्य व्याख्यानम् अत्र लीलैव केवलम् इति भाष्यकारैः उक्तं तर्हि केवलं लीला लीलायाः कैवल्यं लीला च केवलं लीला केवलम् इति खलु वक्तव्यं स्वार्थेष्यन्य तत् लीला कैवल्यम् इति केवलं लीला इत्यर्थः लीला कैवल्यम् इत्युक्ते कैवल्यम् इति अन्यः कोऽपि अर्थो नास्ति भावार्थो न विवक्षितः स्वार्थेष्यन्य इति उक्तं व्याख्यासु तथा च तत्र भावार्थो न विवक्षितः लीला एव केवलम् इत्यर्थः जातं न हि ईश्वरस्य प्रयोजनान्तरं निरूप्यमाणं न्यायतः श्रुतितो वा सम्भवति ईश्वरस्यापि किञ्चित् प्रयोजनान्तरम् आलोच्यतां भोः आलोच्यमाने सति भवता ईश्वरस्यापि किञ्चित् प्रयोजनं लभ्यते कदाचित् इति तत् परे वदन्ति कथमिति मम आश्चर्यमस्ति ईश्वरस्यापि भोगो वर्तते इति अङ्गीकुर्वन्ति विशिष्टाद्वैतिनः माध्वाश्च वदन्ति ईश्वरस्य भोगो वर्तते इति अङ्गीकुर्वन्ति अवाप्तसमस्तकामत्वं च वदन्ति कथमिति न ज्ञायते अस्माभिस्तु न स्वीक्रियते ईश्वरस्य भोगो न स्वीक्रियते तदेव ते प्रष्टव्याः न ज्ञायते मया न हि ईश्वरस्य प्रयोजनान्तरं निरूप्यमाणं न्यायतः श्रुतितो वा सम्भवति न च स्वभावः पर्यनियोक्तुं शक्यते तर्हि स्वभाव एव अयम् इति वक्तव्यं जगत्सृष्ट्यनुकूला प्रवृत्तिर्भवति इत्युक्ते स्वभावः इत्यस्यापि अर्थः अवगन्तव्यः चार्वाकैः खलु स्वभाववादः स्वीकृतः स्वभावः इति उक्त्वा न युष्माभिर्न गन्तव्यं स्वभावः इति चार्वाकवादः खलु विशिष्य श्वेताश्वतरोपनिषदि स्वभाव एव अयम् इति पक्षः खण्डितः श्रुतिरेव स्वयं तं पक्षम् उद्भाव्य खण्डयति एवं न वक्तव्यम् इति तर्हि स्वभाव एव अयम् इति कथमुच्यते इत्युक्ते अत्र स्वभावः इति कथनस्य कियन्मात्रम् उद्देश्यमस्ति इति चेत् प्रयोजन अनुसन्धानपूर्वकं न स्वप्रयोजन अनुसन्धानपूर्वकत्वाभावमात्रम् अत्र विवक्षितं न तु अन्यत् किमपि तत्र निष्कारणकमित्यर्थः चार्वाकमते जगत्सृष्टिः कारणं विना भवति इत्यर्थे तत्र स्वभाववादः इत्युच्यते किमपि निमित्तान्तरम् अनपेक्ष्य परमेश्वरस्य तथा न अपेक्षा परमेश्वरस्य सृष्टिः प्राणिप्रयोजनार्थः सृष्टिः एवं खलु तर्हि प्राणिकर्मानुसारं प्राणिनां कृते क्रियमाणा इयं सृष्टिः इत्युक्ते निमित्तम् अपेक्षैव तस्मात् तत्र यः खण्डितः स्वभाववादः सः अत्र स्वीकृतः इति न अत्र तर्हि स्वभावः इति किमर्थम् उक्तं स्वप्रयोजन अनपेक्षत्वम् अयं स्वभावः स्वप्रयोजनम् अनपेक्ष्य करोति इति कृत्वा स्वभावः इत्युक्तं यथा अस्माकं हासरोदनादयः अत्यन्तदुःखे सति रोदनं जायते इति स्वभावः अस्माकं किं कुर्मः इति किमर्थं रोदिषि इति पृष्टे कारणं वदामः अस्तु कारणमस्तु तथापि किमर्थं रोदिषि इत्युक्ते रोदनं न करोमि जायते इति खलु अनुभवः
सः कुतः इत्युक्ते स्वभावः इतिवत् अत्र स्वभावशब्दः प्रयुक्तः। यद्यप्यस्माकम् इयं जगद्बिम्बरचना गुरुतरसंरम्भा इव आभाति तथापि परमेश्वरस्य लीलैव केवला इयम् अपरिमितशक्तित्वात्। जगद्बिम्बरचना गुरुतरसंरम्भा इति अस्माकम् आभाति, तस्य दृष्ट्या अस्ति वा नास्ति? यदि नाम लोके लीलास्वपि किञ्चित् सूक्ष्मं प्रयोजनम् उत्प्रेक्ष्येत तदेव प्रथम राजामात्यदृष्टान्ते अस्वारस्यं तद् स्वयमेव भाष्यकारः कथयति। यदि नाम लोके लीलास्वपि किञ्चित् सूक्ष्मं प्रयोजनं स्वप्रयोजनं तदनुसन्धानं च अस्ति इति उत्प्रेक्ष्येत तथापि नैव अत्र किञ्चित् प्रयोजनम् उत्प्रेक्षितुं शक्यते। अत्र तु किमपि प्रयोजनं तद्वदेव उत्प्रेक्षितुं न शक्यते आप्तकामश्रुतेः। अप्रवृत्तिः उन्मत्तप्रवृत्तिर्वा परमेश्वरस्य अप्रवृत्तिरेव भवतु अथवा उन्मत्तवत् प्रवृत्तिर्भवतु इत्यपि न कल्पनीयं। सृष्टिश्रुतेः सर्वज्ञत्वश्रुतेश्च न चेयं परमार्थविषया सृष्टिश्रुतिः अविद्याकल्पितनामरूप व्यवहारगोचरत्वात् ब्रह्मात्मभावप्रतिपादनपरत्वाच्च इत्येतदपि नैव विस्मर्तव्यम्। इदं न विस्मर्तव्यम् इति पुनः पुनः किमर्थम् उच्यते इत्युक्ते लोकदृष्टन्यायस्य क्वचित् स्वल्पांशेन अननुसरणेपि वयं भवता न प्रष्टव्याः। कुतः सत्यभूता इयं सृष्टिः लक्षणयुक्ता इति वयं यदि तस्मिन् पक्षे ये तिष्ठन्ति ते प्रष्टव्याः। यथा कथञ्चित् दृष्टान्तं वयं दातुं शक्नुमः इति पूर्वमेव प्रदर्श्य इदमुच्यते। दृष्टान्तः अपेक्षते वा? अनेके दृष्टान्तः मया प्रदर्शिताः। तान् दृष्टान्तान् दृष्ट्वा भवदीय तर्कः भवता त्यक्तव्यः। तेष्वपि दृष्टान्तेषु ईषदस्वारस्यमस्ति इति क्वचित् उच्येत, तथापि अस्माकं पक्षः न उपेक्षितुं शक्यते। किमर्थम् इत्युक्ते सत्यभूता इयं सृष्टिः इति ये वदन्ति तैः एव वस्तुगत्या एतेषां प्रश्नानाम् उत्तरं समाधानं वक्तव्यं। न हि वयं किञ्चित् दृष्टान्तं दृष्ट्वा श्रुत्यर्थं स्वीकुर्मः। एते सर्वे दृष्टान्ताः बुद्ध्युपारोहार्थाः। यदि अनुमानेन तत्त्वं कल्पयिष्यामः तदा एव वास्तविकदृष्टान्तः अपेक्षते। लोके एवम् अस्ति वा इत्युक्ते भवितुमर्हति इति किञ्चित् दृष्टान्तस्तु बुद्ध्युपारोहार्थं कल्पयामः। तत्र ईषत् किं सामञ्जस्याभावेपि अस्ति चेदपि श्रुत्यर्थो न उपेक्षितुं शक्यते। यतोहि श्रुतेस्तात्पर्येण प्रतीयमानत्वात् तस्य अर्थस्य। अतः यदि उपर्युपरि कश्चित् वादी पृच्छति तर्हि इदं ब्रह्मास्त्रं प्रयोक्तव्यमेव इति न विस्मर्तव्यं, कदापि न विस्मर्तव्यम् इत्युक्तम्। एवम् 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 अतः अनिर्वचनीयतायां प्रपञ्चस्य अनिर्वचनीयतायां सृष्ट्यादिव्यवहारस्य परमात्मनः जगत्कारणत्वस्यापि अनिर्वचनीयत्वमेव खलु। तदपि पारमार्थिकं नास्ति। एवञ्च परमात्मनः जगत्कारणत्वस्यापि अनिर्वचनीयत्वव्यवस्थापने तत् तात्पर्यग्राहकं भविष्यति। लौकिकन्यायस्य अत्र सामञ्जस्याभावः भवतु सामञ्जस्याभावः इति। यथाशक्ति सामञ्जस्यमपि मन्दानां कृते वयं व्युत्पादयामः, तदभावेपि न महती क्षतिः इत्यपि अन्यो विशेषः। अनिर्वचनीयम् इत्युक्ते प्रातिभासिकम् इति कथमर्थः? प्रातिभासिकं व्यावहारिकम् इति द्वेधा।